श्रियाञ्जनेयष्टोत्तरशतनामस्तोत्रम् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदर्शिता देवी अशोकवनिकाच्छेत्ता सर्वमायामि भञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृता सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वमन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरप्रभुः बलसिद्धिकरः सर्वमिद्यासम्पत्प्रदायकः कपिसेनायकश्च भविष्यचतुरानः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धलम्बमानशिखोज्वलः गान्धर्वविद्या तत्पज्ञः महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोक्तारकः प्राज्ञः रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतः बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तः दैत्यकार्यमिघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनश्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थः लङ्का पुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षः वार्धिमैनाकपूजितः कमणि कृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसम्भाता महारावणमर्दनः स्फटिका भो वागधीशः नवव्याकृतिपण्डितः चतुर्बाहुद्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवनि नगाहत् शुचिर्वाग्मी दृढमृतः काननेमि प्रमधनो हरिमर्कटमर्कटः दान्तशान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकदानोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखः रुद्रवीर्यसमुद्भवः इन्द्रजित्पहितामोघब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुल्लोकपूज्यः जाम्बवत प्रीति वर्थना सीता समेत श्रीराम पाद सेवा धुरंधरा इच्छे श्री हनुमतो नाम नाम अष्टोतरम् सेतम् एकपठे चुनुयानिच्यम् सर्वान कामना मापनुयाः శ్రీమంజ వీడియో నచ్చితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి